ఎమ్మెల్సీ జీవన్ రెడ్డికి నిజామాబాద్ పార్లమెంట్ అభ్యర్థిగా కాంగ్రెస్ పార్టీ ప్రకటించిన నేపథ్యంలో గురువారం నాడు దరూర్ క్యాంపులోని కోదండరామాలయాన్ని ఆయన సందర్శించి ప్రత్యేక పూజలు చేశారు. ఈ సందర్భంగా ఆలయ అర్చకులు స్వాగతం పలికి స్వామివారి శేషవస్త్రంతో పాటు మతాశీర్వచనం చేసి తీర్థప్రసాద వితరణ చేశారు. ఈ కార్యక్రమంలో ఆలయ కార్యవర్గ సభ్యులు, కాంగ్రెస్ పార్టీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुग्रमः नमो ब्रह्मणे नमस्ते वायोतमेव प्रत्युषा विश्ववेदाः हस्तिनस्तार्चो अरिष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातो शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुग्रमः नमो ब्रह्मणे नमस्ते वायोतमेव प्रत्यक्षं ब्रह्मासि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्नो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परमहेश्वरः ॐ भद्रं कर्णेऽपि शृणुयाम देवाः भद्रं पश्येमाक्षपेत्राः त्रैरङ्गय्यम् उतामृतत्वशेषानः यदन्नेनाधिरोऽभिजाः देवा यज्ञमदन्वद वसन्तो अस्याधीताजं ग्रीष्मयुग्म शरद्धविधानाः अबद्धन् पुरुषं भजम् तयज्ञं बलिः जयप्राक्षन् पुरुषं जातमकृतः चये तस्माद्यज्ञा सर्वहुतः रुजसामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्यवरार्थे श्वेतवराकल्पे वैवत्वं तरेकयुगे प्रधापादयाः दक्षिणे तीरे कोराजदीशे रामक्षेत्रदीये वरदेशास्य नन्दिवाहन गोत्रोद्भवस्य जमानस्य नामधेयस्य जीवन रेड्डी नामधेयस्य धर्मपत्नीनाम्यः अहल्यानाम्यः सह कुटुम्बानाम् क्षेमस्थैर्य कोदण्डसीता रामचंद्र स्वामी कृपाकटाक्ष फलसिद्धिरस्तु ओम उदामृतत्वशेषाणः यदन्नेन विरोहति एतावानस्य महिमा अधोऽध्यायाय महनीय गुणात्मने चक्रवर्ती तनूजाय साय मेघश्यामलमूर्तये पुंसामोहन रूपाय पुण्यश्लोकाय मंगलम् ओम सर्वस्याप्ति सर्वति ओम श्री सीता रामचंद्र स्वामी देवताये नमो नमः आनंद मंगल वीराजनं समर्पयामि नमस्करोमि पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा अवा अवा पुष्पल्लाण्डु फल्लायिरत्ताण्डु फलकोटि नूरायिरम् मुन्शेवडिय विदुरुक्कः पूराः वेदानशेषान् आयुष्येवेन्द्रियै प्रतिष्ठति श्री कृपाकटाक्ष फलसिद्धिरस्तु राजकीयरङ्गेन उन्नतस्थायि प्राप्तिरस्तु तथास्तु शुभम् ओम अकाल मृत्युहरणं सर्वपावनिवारणं श्री कोदण्डसीता रामचंद्र स्वामी पादोदकं पावनं शुभम् ओम अकाल मृत्युहरणं सर्वपावनिवारणं श्री अकाल श्री कोदण्डसीता रामचंद्र स्वामी पादोदकं पावनं शुभम् अकाल मृत्युहरणं सर्वपावनिवारणं श्री कोदण्डसीता रामचंद्र स्वामी पादोदकं सोमो वा एतस्य राज्यमादवन्ति एतावन्तो वै